श्री परमात्मने नमः श्रीमद् भगवत गीता अथ श्री पंचदशोध्याय श्रीभगवाच ऊर्धमूलमशाखशुर प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्नं वेदसवेदवेत् अधो अधश्चोध्वं प्रसस्ता प्रसतास्तस्य शाखा गुडप्रबद्धा विषयप्रवाला अधश मूल मूलान्यनुसन्ततानि ष्यलोके न रूपमस्ये नान्तो न ना चादीर्न नान्तो न ना चादीर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेणन्द्रेण चित्वा तत पद तरीमतव्यस्मा यहाँ निवर्त निवर्त भूय तमे चातम पुषम प्रपद्ये यत प्रव प्रवृत्ति प्रसता पुराणी निर्माण मोहा जित संग दोषा अध्यात्मनित्या विनिवर्त कामा द्वंद्वे द्वंद्वेर विमुक्ताः सुख दुख संगेर गच्छन्ति मुडाः पद्मव्ययं तत् नतत्पाशयते सूर्यो

प्रक प्रकृतिस्थानि कर्षति शरीरै यद्वाप्नोति यच्चाप्युत्क्रामतिश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् शोष् शो च शो च शो च रसनं च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि मुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात् पश्यन्त्यात्मन् पश्यन्तत्यात्मन्यवस्थितं यतो यतन् यत यतन्तोऽप्यकृतात्मानो यतन्त नैनं पश्यन्त चेत् सः यदादित्यगतन्तेजो जगद्भासयते खिलम् यचन्द्रमसि यच्चाग्नौ ततते जो विद्धिमामकम् गम गमा विश्य च भूतानि धारयाम्यह मोजसा पुष्णार्मि च औषधीर् सोमो भूत्वा नेसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापान समायुक्तः पञ्चामन्यैश्चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मतस्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके शर क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽ क्षर उच्यते उत्तमः पुरुषत्वन्य पर परमामे परमात्मेत्युदारुतह यो लोकत्रयमाविश्य विभर्तव्यय ईश्वरः यस्मा यस्माक्षरमति तोहं अक्षरादपि चोत्तमः अतो के वेदे च प्रतित पुरुषोत्तमः यो मामेव सम यो मामेव मसम्मूढो जानाति पुरुषोत्तमम् तमम इ स भजतिमान ससर्वद्वजतिमान सर्वभावेन भारत इति गृही इति शास्त्रम् इदमुक्तं मया नग एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्री श्रीकृष्ण संवाद पुषोत्तम श्री कृष्णार्पणमस्तु धन्यवाद